आचार्याः नमो नमः। नमस्ते। केचन जनाः वदन्ति यत् संस्कृतं मृतभाषा अस्ति। एवम्। अत्र किं सत्यमस्ति, कृपया प्रकाशयन्तु। विकास महोदय, ये जनाः वदन्ति संस्कृतं मृतभाषा, तेषां ज्ञानं मृतम्। यतोहि अस्माकं उत्तराखण्डस्य हिमाचलप्रदेशस्य द्वयोः राज्ययोः इदानीं द्वितीया राजभाषारूपेण या भाषा स्थिता अस्ति सा संस्कृतभाषा। अष्टादश संस्कृतविश्वविद्यालयाः भारते कार्यं कुर्वन्ति, तत्र लक्षाधिकाः छात्राः अध्ययनं कुर्वन्ति। इदानीम् अनेके छात्राः शोधकार्यं कुर्वन्ति, अनेके लेखकाः संस्कृतमाध्यमेन लेखं लिखन्ति। भारतरत्नादारभ्य स्त्री पद्मश्री पर्यन्तं पुरस्काराः संस्कृतज्ञाः प्राप्नुवन्ति, तथा च साहित्य अकादमी इत्यादिषु पुरस्कारेषु अपि संस्कृतज्ञानाम् अधिकारः वर्तते। बहुषु राज्येषु संस्कृतज्ञाः राज्यपुरस्कारं प्राप्नुवन्ति। कथं संस्कृतं मृतभाषा? संस्कृतं जीवति, अनन्तकालपर्यन्तं तस्य भविष्यमस्ति।